अघोर ऋषिः अनुष्ठुप्छन्दः संकर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानम् आपाताळनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमूलिविलसत्पुण्येन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकां जपेत् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डं व्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाक्कपर्दा कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रिक्षा रुद्राक्षमालाः सुललितवपुषः शाम्भवा मूर्तिभेदाः रुद्राः श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम् शं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविडं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शैलं च मे शूषा च मे सुदिनं च मे ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतो इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या दहिषु शिवतमा शिवं बभूव ते धनुः शिवाशरं व्याजातवतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्तापि चाकशीः या विशृङ्गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वविज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगिश्च सर्वान् जम्भयन् सर्वाश्च यादुधान्यः असंयस्ताम्रो अरुणबुधबभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु स्थितासो वैशागुं खेडयीमहे असंयो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय वीरुषे अथो ये अस्य सत्त्वालोकं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्रियोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वप अवदत्य धनुस्त्वं सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यं धनुःकपर्दिनो विशल्यो बाणवागुम्भुता अरेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मीढुष्ट्रमहस्ते बभूव ते धनुः तया स्वास्त्वायुधा